नारायणा अखिलगुरो भगवन्नमस्ते। नमस्ते। दशकं 4 अष्टाङ्गयोगः तत्सिद्धिप्रकारः च। कल्यता मम कुरुष्व तावतीम्। कल्यता मम कुरुष्व तावतीम्। कल्यते भवदुपासनं यया। कल्यते भवदुपासनं यया। कल्यता मम कुरुष्व तावतीम्। कल्यता मम कुरुष्व तावतीम्। कल्यते भवदुपासनं यया। कल्यते भवदुपासनं यया। स्पष्टमष्टविधयोगचर्यया। स्पष्टमष्टविधयोगचर्यया। पुष्टयाशु तव तुष्टिमाप्नुयाम्। पुष्टयासु तव तुष्टिमाप्नुयाम्। स्पष्टमष्टविधयोगचर्यया। स्पष्टमष्टविधयोगचर्यया। पुष्टयाशु तव तुष्टिमाप्नुयाम्। पुष्टयासु तव तुष्टिमाप्नुयाम्। कल्यता मम कुरुष्व तावतीं कल्यते भवदुपासनं यया। कल्यता मम कुरुष्व तावतीं कल्यते भवदुपासनं यया। स्पष्टमष्टविधयोगचर्यया पुष्टयाशु तव तुष्टमाप्नुयाम्। स्पष्टमष्टविधयोगचर्यया पुष्टयासु तव तुष्टिमाप्नुयाम्। कल्यता मम कुरुष्व तावतीं कल्यते भवदुपासनं यया। स्पष्टमष्टविधयोगचर्यया पुष्टयाशु तव तुष्टिमाप्नुयाम्। ब्रह्मचर्यदृढतादिभिर्यमैः। ब्रह्मचर्यदृढतादिभिर्यमैः। आप्लवादिनियमैश्च पाविताः। आप्लवादिनिशमैश्च भाविताः। ब्रह्मचर्यदृढतादिभिर्यमैः। ब्रह्मचर्यदृढतादिभिर्यमैः। आप्लवादिनियमैश्च पाविताः। आप्लवादिनिशमैश्च भाविताः। कुर्महे दृढममी सुखासनम्। कुर्महे दृढममी सुखासनम्। पङ्कजाद्यमपि वा भवत्पराः। पङ्कजाद्यमपि वा भवत्पराः। कुर्महे दृढममी सुखासनम्। कुर्महे दृढममी सुखासनम्। पङ्कजाद्यमपि वा भवत्पराः। पङ्कजाद्यमपि वा भवत्पराः। ब्रह्मचर्यदृढतादिभिर्यमैः आप्लवादिनियमैश्च पाविताः। ब्रह्मचर्यदृढतादिभिर्यमैः आप्लवादिनिशमैश्च भाविताः। कुर्महे दृढममी सुखासनं पङ्कजाद्यमपि वा भवत्पराः। कुर्महे दृढममी सुखासनं पङ्कजाद्यमपि वा भवत्पराः। ब्रह्मचर्यदृढतादिभिर्यमैः आप्लवादिनियमैश्च पाविताः। कुर्महे दृढममी सुखासनं पङ्कजाद्यमपि वा भवत्पराः। तारमन्तरमनुचिन्त्य सन्ततम्। तारमन्तरनुचिन्त्य सन्ततम्। प्राणवायुमभियम्य निर्मलाः। प्राणवायुमभियम्य निर्मलाः। तारमन्त्रमनुचिन्त्य सन्ततम्। तारमन्त्रनुचिन्त्य सन्ततम्। प्राणवायुमभियम्य निर्मलाः। प्राणवायुमभियम्य निर्मला हा। इन्द्रियाणि विषयादथापहृत्। इन्द्रियाणि विषयाद तापहृत्। यामहे भवदुपासनोन्मुखाः। यान्महे भवदुपासनोन्मुखाः। इन्द्रियाणि विषयादथापहृत्। इन्द्रियाणि विषयाद तापहृत्। यास्महे भवदुपासनोन्मुखाः। यास्महे भवदुपासनोन्मुखाः। तारमन्त्रमनुचिन्त्य सन्ततं प्राणवायुमभियम्य निर्मलाः। तारमन्तरणु चिन्त्य सन्ततं प्राणवायुमभियम्य निर्मला हा। इन्द्रियाणि विषयादथापहृत्। यास्महे भवदुपासनोन्मुखाः। इन्द्रियाणि विषयाद तापहृत्। यास्महे भवदुपासनोन्मुखाः। तारमन्त्रमनुचिन्त्य सन्ततं प्राणवायुमभियम्य निर्मलाः। इन्द्रियाणि विषयादथापहृत्। यास्महे भवदुपासनोन्मुखाः। अस्फुटे वपुषि ते प्रयत्नतो। अस्फुटे वपुषि ते प्रयत्नतो। धारयेम धिषणा मुहुर्मुहुः। धारयेम धिषणार्मुहुर्मुहुः। अस्फुटे वपुषि ते प्रयत्नतो। अस्फुटे वपुषि ते प्रयत्नतो। धारयेम धिषणा मुहुर्मुहुः। धारयेम धिषणार्मुहुर्मुहुः। तेन भक्तिरसमन्तरार्द्रताम्। तेन भक्तिरसमन्तरार्द्रताम्। उद्वहेम भवदङ्घ्रिचिन्तकाः। उद्वहेम भवदङ्घ्रिचिन्तकाः। तेन भक्तिरसमन्तरार्द्रताम्। तेन भक्तिरसमन्तरार्द्रता। उद्वहेम भवदङ्घ्रिचिन्तकाः। उद्वहेम भवदङ्घ्रिचिन्तकाः। अस्फुटे वपुषि ते प्रयत्नतो। धारयेम धिषणा मुहुर्मुहुः। अस्फुटे वपुषि ते प्रयत्नतो। धारयेम धिषणां मुहुर्मुहुः। तेन भक्तिरसमन्तरार्द्रताम्। उद्वहेम भवदङ्घ्रिचिन्तकाः। तेन भक्तिरसमन्तरार्द्रताम्। उद्वहेम भवदङ्घ्रिचिन्तकाः। अस्फुटे वपुषि ते प्रयत्नतो। धारयेम धिषणा मुहुर्मुहुः। तेन भक्तिरसमन्तरार्द्रताम्। उद्वहेम भवदङ्घ्रिचिन्तकाः। विस्फुटावयवभेदसुन्दरम्। विस्फुटावयवभेदसुन्दरम्। त्वद्वपुः सुचिरशीलनावशात्। त्वद्वपुः सुचिरशीलनावशात्। विस्फुटावयवभेदसुन्दरम्। विस्फुटावयवभेदसुन्दरम्। त्वद्वपुः सुचिरशीलनावशात्। त्वद्वपुः सुचिरशीलनावशात्। अश्रमं मनसि चिन्तयामहे। अश्रमं मनसि चिन्तयामहे। ध्यानयोगनिरतास्त्वदाश्रयाः। ध्यानयोगनिरतास्त्वदाश्रयाः। अश्रमं मनसि चिन्तयामहे। अश्रमं मनसि चिन्तयामहे। ध्यानयोगनिरतास्त्वदाश्रयाः। ध्यानयोगनिरदास्त्वदाश्रया। विस्फुटावयवभेदसुन्दरं त्वद्वपुः सुचिरशीलनावशात्। विस्फुटावयवभेदसुन्दरं त्वत्वपुः सुचिरशीलनावसात्। अश्रमं मनसि चिन्तयामहे ध्यानयोगनिरतास्त्वदाश्रयाः। अश्रमं मनसि चिन्तयामहे ध्यानयोगनिरदास्त्वदाश्रयाः। विस्फुटावयवभेदसुन्दरं त्वद्वपुः सुचिरशीलनावशात्। अश्रमं मनसि चिन्तयामहे ध्यानयोगनिरतास्त्वदाश्रयाः। ध्यायतां सकलमूर्तिमीदृशीम्। ध्यायतां सकलमूर्तिमीदृशीम्। उन्मिषन्मधुरताहृतात्मनाम्। उन्मिषन्मधुरताहृदात्मनाम्। ध्यायतां सकलमूर्तिमीदृशीम्। ध्यायतां सकलमूर्तिमीदृशीम्। उन्मिषन्मधुरताहृतात्मनाम्। उन्मिषन्मधुरताहृदात्मनाम्। सान्द्रमोदरसरूपमान्तरम्। सान्द्रमोदरसरूपमान्तरम्। ब्रह्मरूपमयि तेव भासते। ब्रह्मरूपमयि देव भासते। सान्द्रमोदरसरूपमान्तरम्। सान्द्रमोदरसरूपमान्तरम्। ब्रह्मरूपमयि तेव भासते। ब्रह्मरूपमयि देव भासते। ध्यायतां सकलमूर्तिमीदृशीम् उन्मिषन्मधुरताहृतात्मनाम्। ध्यायतां सकलमूर्तिमीदृशीम् उन्मिषन्मधुरताहृदात्मना मनां। सान्द्रमोदरसरूपमान्तरं ब्रह्मरूपमयि तेव भासते। सान्द्रमोदरसरूपमान्तरं ब्रह्मरूपमयि देव भासते। ध्यायतां सकलमूर्तिमीदृशीम् उन्मिषन्मधुरताहृतात्मनां सान्द्रमोदरसरूपमान्तरं ब्रह्मरूपमयि तेव भासते। तत्समास्वदनरूपिणीं स्थितिम्। तत्समास्वदनरूपिणीं स्थितिम्। त्वत्समाधिमयि विश्वनायक। त्वत्समाधिमयि विश्वनायक। तत्समास्वदनरूपिणीं स्थितिम्। तत्समास्वदनरूपिणीं स्थितिम्। त्वत्समाधिमयि विश्वनायक। त्वत्समाधिमयि विश्वनायक। आश्रिताः पुनरतः परिच्युतौ। आश्रिताः पुनरतः प्रयुच्यतौ। वारभेमहि च धारणाधिकम्। वारभेमहि च धारणाधिकम्। आश्रिताः पुनरतः परिच्युतौ। आश्रिता पुनरतः प्रयुच्यतौ। वारभेमहि च धारणाधिकम्। वारभेमहि च धारणाधिकम्। तत्समास्वदनरूपिणीं स्थितिं त्वत्समाधिमयि विश्वनायक। तत्समास्वदनरूपिणीं स्थितिं त्वत्समाधिमयि विश्वनायक। आश्रिताः पुनरतः परिच्युतौ वारभेमहि च धारणाधिकम्। आश्रिता पुनरतः प्रयुज्यतौ। वारभेमहि च धारणादिकम्। तत्समास्वदनरूपिणीं स्थितिं त्वत्समाधिमयि विश्वनायक। आश्रिताः पुनरतः परिच्युतौ वारभेमहि च धारणादिकम्। इत्थमभ्यसन निर्भरोल्लसत्। इत्थमभ्यसन निर्भरोल्लसत्। त्वत्परात्मसुखकल्पितोत्सवाः। त्वत्परात्मसुखकल्पितोत्सवाः। इत्थमभ्यसन निर्भरोल्लसत्। इत्थमभ्यसन निर्भरोल्लसत्। त्वत्परात्मसुखकल्पितोत्सवाः। त्वत्परात्मसुखकल्पितोत्सवाः। मुक्तभक्तकुलमौलिताङ्गताः। मुक्तभक्तकुलमौलितां गदाः। सञ्चरेम शुकनारदादिवत्। सञ्चरेम सुख नारदादिवत्। मुक्तभक्तकुलमौलिताङ्गताः। मुक्तभक्तकुलमौलितां गदाः। सञ्चरेम शुकनारदादिवत्। सञ्चरेम सुख नारदादिवत्। इत्थमभ्यरस निर्भरोल्लसत् त्वत्परात्मसुखकल्पितोत्सवाः। इत्थमभ्यसन निर्भरोल्लसत् त्वत्परात्मसुखकल्पितोत्सवाः। मुक्तभक्तकुलमौलिताङ्गताः सञ्चरेम शुकनारदादिवत्। मुक्तभक्तकुलमौलितां गदाः। सञ्चरेम सुखनारदादिवत्। इत्थमभ्यसन निर्भरोल्लसत् त्वत्परात्मसुखकल्पितोत्सवाः। मुक्तभक्तकुलमौलिताङ्गताः सञ्चरेम शुकनारदादिवत्। त्वत्समाधिविजये तु यः पुनः। त्वत्समाधिविजये तु यः पुनः। मङ्क्षुमोक्षरसिकः क्रमेण वा। मङ्क्षुमोक्षरसिकक्रमेण वा। त्वत्समाधिविजये तु यः पुनः। त्वत्समाधिविजये तु यः पुनः। मङ्क्षुमोक्षरसिकः क्रमेण वा। मङ्क्षुमोक्षरसिकक्रमेण वा। योगवश्यमनिलं षडाश्रयैः। योगवश्यमनिलं षडाश्रयैः। उन्नयत्यज सुषुम्नया शनैः। उन्नयत्यज सुषुम्नया शनैः। योगवश्यमनिलं षडाश्रयैः। योगवश्यमनिलं षडाश्रयैः। उन्नयत्यज सुषुम्नया शनैः। उन्नयत्यज सुषुम्नया शनैः। त्वत्समाधिविजये तु यः पुनः। मङ्क्षुमोक्षरसिकः क्रमेण वा। त्वत्समाधिविजये तु यः पुनः। मङ्क्षुमोक्षरसिकः क्रमेण वा। योगवश्यमनिलं षडाश्रयैः। उन्नयत्यज सुषुम्नया शनैः। योगवश्यमनिलं षडाश्रयैः। उन्नयत्यज सुषुम्नया शनैः। त्वत्समाधिविजये तु यः पुनः। मङ्क्षुमोक्षरसिकः क्रमेण वा। योगवश्यमनिलं षडाश्रयैः। उन्नयत्यज सुषुम्नया शनैः। लिङ्गदेहमपि सत्यजन्नथो। लिङ्गदेहमपि सत्यजन्नतो। लीयते त्वयि परे निराग्रहः। लीयते त्वयि परे निराग्रह। हा। लिङ्गदेहमपि सत्यजन्नथो। लिङ्गदेहमपि सत्यजन्नतो। लीयते त्वयि परे निराग्रहः। लीयते त्वयि परे निराग्रहः। ऊर्ध्वलोककुतुकीतुमूर्धतस्। ऊर्ध्वलोककुतुकी तु मूर्ततस्। सार्धमेव करणैर्निरीयते। सार्ध्वमेव करुणैर्निरीयते। ऊर्ध्वलोककुतुकीतुमूर्धतस्। ऊर्ध्वलोककुतुकी तु मूर्धतस्। सार्धमेव करणैर्निरीयते। सार्ध्वमेव करुणै निरीयते। लिङ्गदेहमपि सत्यजन्नथो लीयते त्वयि परे निराग्रहः। लिङ्गदेहमपि सत्यजन्नतो लीयते त्वयि परे निराग्रहः। ऊर्ध्वलोककुतुकीतुमूर्धतः सार्धमेव करणैर्निरीयते। ऊर्ध्वलोककुतुकी तु मूर्धतः सार्ध्वमेव करणैर्निरीयते। लिङ्गदेहमपि सत्यजन्नथो लीयते त्वयि परे निराग्रहः। ऊर्ध्वलोककुतुकीतुमूर्धतः सार्धमेव करणैर्निरीयते। अग्निवासरवलर्क्षपक्षगैः। अग्निवासरवलर्क्षपक्षकैः। उत्तरायणजुषा च दैवतैः। उत्तरायणजुषा च दैवतैः। अग्निवासरवलर्क्षपक्षगैः। अग्निवासरवलक्षपक्षकैः। उत्तरायणजुषा च दैवतैः। उत्तरायणजुषा च दैवतैः। प्रापितो रविपदं भवत्परो। प्रापितो रविपदं भवत्परो। मोदवान् ध्रुवपदान्तमीयते। मोदवान् ध्रुवपदान्तमीयते। प्रापितो रविपदं भवत्परो। प्रापितो रविपदं भवत्परो। मोदवान् ध्रुवपदान्तमीयते। मोदवान् ध्रुवपदान्तमीयते। अग्निवासरवलर्क्षपक्षगैः उत्तरायणजुषा च दैवतैः। अग्निवासरवलक्षपक्षकैः उत्तरायणजुषा च दैवतैः। प्रापितो रविपदं भवत्परो मोदवान् ध्रुवपदान्तमीयते। प्रापितो रविपदं भवत्परो मोदवान् ध्रुवपदान्तमीयते। अग्निवासरवलर्क्षपक्षगैरुत्तरायणजुषा च दैवतैः। प्रापितो रविपदं भवत्परो मोदवान् ध्रुवपदान्तमीयते। हस्तितोतमहरालये यदा। अस्तितोतमहरालये यदा। शेषवक्त्रदहनोष्मणार्द्यते। शेषवक्त्रदहनोष्मणार्द्यते। हस्तितोतमहरालये यदा। अस्तितोतमहरालये यदा। शेषवक्त्रदहनोष्मणार्द्यते। शेषवक्त्रदहनोष्मणार्यते। ईयते भवदुपाश्रयस्तदा। ईयते भवदुपाश्रयस्तदा। वेधसः पदमतः पुरैव वा। वेधसः पदमतः पुरैव वा। ईयते भवदुपाश्रयस्तदा। ईयते भवतु भाश्रयस्तदा। वेधसः पदमतः पुरैव वा। वेदसः पदमदः पुरैव वा। अस्थितोऽथ महरालये यदा शेषवक्त्रदहनोष्मनार्द्यते। अस्थितोतमहरालये यदा शेषवक्त्रदहनोष्मणार्त्यते। ईयते भवदुपाश्रयस्तदा वेधसः पदमतः पुरैव वा। ईयते भवतु भाश्रयस्तदा वेदसः पदमदः पुरैव वा। अस्थितोऽथ महरालये यदा शेषवक्त्रदहनोष्मनार्द्यते। ईयते भवदुपाश्रयस्तदा वेधसः पदमतः पुरैव वा। तत्र वा तव पदेऽथ वा वसन्। तत्र वा तव पदे तवा वसन्। प्राकृतप्रलय एति मुक्तवाम्। प्राकृतप्रलय एति मुक्तताम्। तत्र वा तव पदेऽथ वा वसन्। तत्र वा तव पदे तवा वसन्। प्राकृतप्रलय एति मुक्तवाम्। प्राकृता प्रलय एति मुक्तवाम्। स्वेच्छया खलु पुरापि मुच्यते। स्वेच्छया खलु पुरापि मुच्यते। संविभिद्य जगदण्डमोजसा। संविभिद्य जगदण्डमोजसा। स्वेच्छया खलु पुरापि मुच्यते। स्वेच्छया खलु पुराभिमुच्यते। संविभिद्य जगदण्डमोजसा। संविभिद्य जगदण्डमोजसा। तत्र वा तव पदेऽथ वा वसन् प्राकृतप्रलय एति मुक्तवाम्। तत्र वा तव पदे तवा वसन् प्राकृतप्रलय प्रलयेति मुक्तवाम्। स्वेच्छया खलु पुरापि मुच्यते संविभिद्य जगदण्डमोजसा। स्वेच्छया खलु पुराभिमुच्यते संविभिद्य जगदण्डमोजसा। तत्र वा तव पदेऽथ वा वसन् प्राकृतप्रलय एति मुक्तवाम्। स्वेच्छया खलु पुरापि मुच्यते संविभिद्य जगदण्डमोजसा। तस्य च क्षितिपयो महो निलत्। तस्य च क्षितिपयो महोन्निलत्। यो महत्प्रकृतिसप्तकावृत्तिः। यो महत्प्रकृतिसप्तकावृत्तिः। तस्य च क्षितिपयो महो निलत्। तस्य च क्षितिपयो महोन्निलत्। यो महत्प्रकृतिसप्तकावृत्तिः। यो महत्प्रकृतिसप्तकावृत्तिः। तत्तदात्मकतया विशन् सुखी। तत्तदात्मगदया विशन् सुखीः। याति ते पदमनावृतं विभो। याति ते पदमनावृतं विभो। तत्तदात्मकतया विशन् सुखी। तत्तदात्मगदया विशन् सुखी। याति ते पदमनावृतं विभो। याति ते पदमनावृतं विभो। तस्य च क्षितिपयो महो निलत्। यो महत्प्रकृतिसप्तकावृत्तिः। तस्य च क्षितिपयो महो निलत्। यो महत् प्रकृतिसप्तकावृत्तिः। तत्तदात्मकतया विशन् सुखी याति ते पदमनावृतं विभो। तत्तदात्मकतया विशन् सुखी याति ते पदमनावृतं विभो। तस्य च क्षितिपयो महो निलत्। यो महत्प्रकृतिसप्तकावृत्तिः। तत्तदात्मकतया विशन् सुखी याति ते पदमनावृतं विभो। अर्चिरादिगतिमीदृशीं व्रजन्। अर्चिरादिगतिम् ईदृशी व्रजन्। विच्युतिं न भजते जगत्पते। विच्युतिं न भजते जगत्पते। अर्चिरादिगतिमीदृशीं व्रजन्। अर्चिरादिगतिमीदृशीं व्रजन्। विच्युतिं न भजते जगत्पते। विच्युतिं न भजते जगत्पते। सच्चिदात्मकभवद्गुणोदयान्। सच्चिदात्मकभवन् भवद्गुणोदयान्। उच्चरन्तमनिलेश पाहि माम्। उच्चरन्तमनिलेश पाहि माम्। सच्चिदात्मकभवद्गुणोदयान्। सच्चिदात्मक भवद्गुणोदयान्। उच्चरन्तमनिलेश पाहि माम्। उच्चरन्तमनिलेश पाहि माम्। अर्चिरादिगतिमीदृशीं व्रजन् विच्युतिं न भजते जगत्पते। अर्चिरादिगतिम् ईदृशी व्रजन् व्युच्युतिं न भजते जगत्पते। सच्चिदात्मकभवद्गुणोदयान् उच्चरन्तमनिलेश पाहि माम्। सच्चिदात्मक भवद्गुणोदयान् उच्चरन्तमनिलेश पाहि माम्। अर्चिरादिगतिमीदृशीं व्रजन् विच्युतिं न भजते जगत्पते। सच्चिदात्मकभवद्गुणोदयान् उच्चरन्तमनिलेश पाहि माम्। सर्वत्र गोविन्दनामसङ्कीर्तनं गोविन्द गोविन्द। श्रीगुरुवायूरप्पा चरणं। नारायण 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 नारायण।